वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः सर्वाभ्यश्च स्वागतं सुस्वागतं च व्यवहरामि। अहं प्रोफेसर किशोरचंद्र पाढ़ी। अधुना लघुशब्देन्दु शेखर ग्रन्थस्य संज्ञा प्रकरणस्य विषयद्वयम् आधारीकृत्य चर्चा करिष्यते। आदौ हलन्त्यं न विभक्तौ तुस्माः इति अनयोः अनन्याश्रयदोष परिहारः, तदनन्तरम् आदिरन्त्येन सहेता इति सूत्रस्य व्याख्यानम् इति एतत् विषयद्वयम् आधृत्य विचारः करिष्यते। अस्य पाठस्य ये मुख्यांशाः सन्ति ते भवन्ति: सूत्रार्थः, उपक्रमः, अपवादशास्त्रं व्यर्थम् इति शंका समाधानं च, लक्षैकचक्षुष्कस्य अर्थबोध प्रकारः, कयटमते प्रकल्प्य इत्यस्य अर्थ प्रतिपादनं, कयटमत खंडनं, न विभक्तौ तुस्माः हलन्त्यम् इति अनयोः अनन्याश्रयः, सूत्रे गृहीतानां पदानां प्रयोजन विचारः, सूत्रे संज्ञासंज्ञे निरूपणं, स्वमिति अनुवर्तनस्य फलं तत्प्रत्याख्यानं च, आद्यन्तयोः संगति प्रदर्शनम्। आदौ उपक्रमः। हलन्त्यम् इति इत्संज्ञा विधायकं सूत्रं, न विभक्तौ तुस्माः इति इत्संज्ञा निषेध सूत्रं, विभक्ति घटकानां तवर्ग सकार मकाराणां इत्संज्ञा निषिध्यते अनेन सूत्रेण। अतः हलन्त्यम् इति उच्छर्ग सूत्रं न विभक्तौ तुस्मा भवति अपवादसूत्रम्। अपवादसूत्रस्य वाक्यार्थबोध अनन्तरम् उच्छर्गसूत्रस्य वाक्यार्थबोधः इति नियमो अस्ति। न विभक्तौ तुस्माः इति सूत्रस्य अपवादतया तस्य पूर्वं वाक्यार्थबोधः आवश्यकः, परन्तु वाक्यार्थबोधे पदार्थ उपस्थितिः कारणम् इत्यपि नियमो वर्तते। अत्र सूत्रे विभक्तिपदं वर्तते। विभक्तिपदार्थस्य ज्ञानं यावत् पर्यन्तं न भवति तावत् पर्यन्तं न विभक्तौ तुस्माः इति सूत्रस्य वाक्यार्थबोधो न संभवति। विभक्तिश्च इति सूत्रेण सुप्तिङ्गोः विभक्ति संज्ञा विधीयते। अतः विभक्ति ज्ञानं सुप्तिज्ञानाधीनं। सुप्तिङ्गोः ज्ञानम् आदिरन्त्येन सहेता इति सूत्रस्य वाक्यार्थबोधोत्तरम् एव संभवति। तद्बोधस्य हलन्त्यम् इति सूत्रस्य वाक्यार्थबोधाधीनः एवंच परस्पर अपेक्ष रूप दूषकता अत्रापि वर्तते। एवंच पूर्ववत् हलन्त्यं न विभक्तौ तुस्माः इति अनयोः सूत्रयोः अनन्याश्रय दोषः भवति। इतः पूर्वम् आदिरन्त्येन सहेता हलन्त्यम् अनयोः अनन्याश्रय दोषः आसीत्, परन्तु अत्रापि हलन्त्यं न विभक्तौ तुस्माः इति अनयोः सूत्रयोः अनन्याश्रय दोषः आपतति। आदिरन्त्येन सहेता हलन्त्यम् इति अनयोः सूत्रयोः अनन्याश्रयस्य समाधाने अपि हलन्त्यं न विभक्तौ तुस्माः इति अनयोः सूत्रयोः तादृशदोषः
तदवस्थः एव अस्य दोषस्य परिहाराय नागेषु यतते। अधुना अनन्याश्रय दोष परिहारः इत्यस्मिन् विषये विचारः उपस्थाप्यते। अपवाद शास्त्रीय वाक्यार्थे निष्पन्ने एव उच्छर्गशास्त्रस्य वाक्यार्थबोधः प्रामाणिको भवति। अपवाद शास्त्रीय वाक्यार्थ पर्यालोचनात् अपि पूर्वं पदपदार्थ उपस्थितौ संशयात्मकः बोधः समुपपद्यते। सामान्यतः उपदेशे अन्त्यं हल् इत्संज्ञकः इति अर्थे व इति अर्थं मनसि निधाय सुप्तिं प्रत्याहारः निष्पद्यते। ततः न विभक्तौ तुस्माः इति सूत्रस्य वाक्यार्थबोधः निष्पन्नः। ततः विभक्तिस्थ तवर्ग सकारमकारं विहाय अन्त्यस्य हल् इत्संज्ञा विधीयते। तदानीं प्रामाण्यबोध जायते। अर्थात हलन्त्यम इत्यनेन सूत्रेण सामान्यतया अन्त्ये विद्यमानानां हल्वर्णानां इत्संज्ञा भवति, किन्तु न विभक्तौ तुस्माः इति निषेधसूत्रेण तवर्गस्थाः ये वर्णाः सकार मकारश्च इत्संज्ञकाः न भवन्ति। तर्हि अत्र सूत्रे विभक्तिपदं वर्तते। तत्र विभक्तिश्च इत्यनेन सूत्रेण विभक्तिसंज्ञा विधीयते। सुप्तिङ्गौ विभक्तिसंज्ञौ स्तः इति सूत्रार्थः। सुप् इति एकः प्रत्याहारः, तिङ् इति एकः प्रत्याहारः। तर्हि आदौ इत्संज्ञा ज्ञानं, ततः सुप्रत्याहार ज्ञानं, ततः तिङ् प्रत्याहार ज्ञानं, ततः न विभक्तौ तुस्मा इति सूत्रेण निषेध वा न विभक्तौ तुस्मा इति सूत्रस्य वाक्यार्थबोधः जायते। एवं विभक्तिस्थ तवर्ग सकारमकारं विहाय हलन्त्यम इति सूत्रस्य प्रवृत्तिर्भवति। एवं च संशयात्मकेन ईत्पदशक्ति ज्ञाने आदिरन्त्येन इत्यस्य उपस्थितिर्भवति। एवं च शुभादि प्रत्याहारो निष्पद्यते। तदुक्तं नागेशेन अपवाद वाक्यार्थबोधात् पूर्वं पदपदार्थ उपस्थितौ उच्छर्ग वाक्यार्थबोधे प्रतिबंधक अभावात् नागेशेन समाहितम्। अत्र आदौ उच्छर्ग वाक्यार्थबोधः भवति, तदनन्तरं वाक्यार्थबोधः स्यात्। अत्र प्रतिबंधकः नास्ति इति नागेशस्य अभिप्रायः। यदि पदस्य उपस्थितिः भवति, पदार्थस्य उपस्थितिः भवति, तर्हि वाक्यार्थबोधः न्यूनमेव स्यात्। उच्छर्गसूत्रं भवति हलन्त्यम् इति, हल् पदस्य अर्थबोधः भवति, अन्त्यं पदस्य अर्थबोधः भवति। अतएव वाक्यार्थबोधः भवत्येव, तत्र नास्ति कोऽपि बाधः प्रतिबंधको वा। अर्थात् निषेध रूप अपवाद शास्त्रीय वाक्यार्थबोधात् प्राक् सामान्य रूपेण पदपदार्थ उपस्थितौ उच्छर्गशास्त्रस्य वाक्यार्थबोधे न कोऽपि बाधः इति नागेशस्य अभिप्रायः। एवं तेनैव उक्तम् अभावज्ञाने अर्थात् नयपदेन निषेध ज्ञाने
प्रतियोगी ज्ञानम आवश्यकम। कः प्रतियोगी? यस्य अभावः स प्रतियोगी, यथा घटाभावः। अत्र अभावज्ञाने घटज्ञानस्य आवश्यकता अस्ति। अभावज्ञाने प्रतियोगी ज्ञानम कारणम, परंतु प्रतियोगी ज्ञाने अभाव ज्ञानम अर्थात निषेध ज्ञानम न आवश्यकम। प्रतियोगी ज्ञानम बिना निषेध वाक्यार्थ बोध न संभवते। इत्थम हलन्त्यम न विभक्तौ तुस्माः इति अनयोः सूत्रयोः अनन्याश्रय दोषः नास्ति इति नागेशेन प्रतिपादितम्। निषेध शास्त्रम अर्थात अपवाद शास्त्रम व्यर्थम इति शंका अस्मिन् विषये विचारः उपस्थाप्यते। यदि अपवाद शास्त्रस्य वाक्यार्थबोधं विना उच्छर्ग शास्त्रस्य वाक्यार्थबोधो भविष्यति तर्हि इष्टसिद्धि न भवति। यथा यस् प्रत्ययस्य सकारस्य इत्संज्ञा स्यात्। इष्टस्थले निषेधशास्त्र विषये उच्छर्गशास्त्रस्य प्रवृतौ भुक्तवन्तं प्रति मा भुङ्क्था इति किं तेन कृतम् इति न्यायेन निषेधशास्त्रं व्यर्थं भविष्यति। यथा कश्चन भोजनं कृतवान् तं कश्चित् प्रतिषेधेत् मा भोजनं कार्षीति, तत्र निषेधवचनं व्यर्थं स्यात्। तथैव जस् इत्यत्र हलन्त्यम् इति सूत्रेण इत्संज्ञायां जातायां ततः न विभक्तौ तुस्मः इति सूत्रेण विहितः निषेधः व्यर्थः इति शंका आगच्छति। नेक्स्ट, अतः पूर्वं हि अपवादाः अभिनिविशन्ते पश्चात् उच्छर्गाः इति न्यायः प्रातिपदिकार्थ सूत्रे भाष्ये पठितः। अर्थात उच्छर्ग वाक्यार्थबोधात् प्राक् अपवाद शास्त्रस्य वाक्यार्थबोधः आवश्यकः। अतः पूर्ववत् अनन्याश्रय दोषः निपतति। अत्र समाधानम् उपस्थाप्यते। वैयाकरण संप्रदाये द्विविधो वैयाकरणो दृश्यते। एकः लक्षणैकचक्षुष्कः, अपरः लक्ष्यैकचक्षुष्कः। लक्षणं पाणिनीयसूत्रम् एकं प्रधानं चक्षुः नाम ज्ञापकं यस्य स लक्षणैकचक्षुष्कः। मादृशाः वैयाकरणाः लक्ष्यम् एकं प्रधानं चक्षुः ज्ञापकं यस्य स लक्ष्यैकचक्षुष्कः महर्षि पाणिन्यादिः। वस्तुतः पूर्वं हि अपवादा अभिनिविशन्ते पश्चात् उच्छर्गाः इत्यस्य अयं भावः नागेशेन प्रतिपादितः यत् यः सूत्रवार्तिक भाष्यादि वचनैः प्रयोगाणां साधुत्वं प्रतिपादयति। लक्षणैकचक्षुष्कस्य उद्देश्यतावच्छेदकावच्छिन्ने सर्वत्र उच्छर्गकृत संस्कार बुद्धौ उच्छर्ग अपवादयोः विषय व्यवस्था अनापत्या भुक्तवन्तं प्रति मा भुङ्क्था इति वाक्यस्य इव अपवादशास्त्र वैयर्थ्यापत्या अपवादशास्त्र पर्यालोचनेन
तद विषय लक्ष्य संस्कारम निर्णीय तद अविषयम तत्तत् लक्ष्यम तत्तद विषय वाक्य उपप्लव द्वारेण उच्छर्गेण संस्करोति अन्यथा विकल्पापत्ति इति नागेशेन समाहितम्। अस्य इदमेव तात्पर्यं भवति। पाणिनि कात्यायन पतंजलि भिन्नस्य मादृशस्य लक्षणैक चक्षुष्कस्य उच्छर्ग शास्त्रीये उद्देश्यता मात्रे सर्वत्र अपवाद शास्त्र विषये सामान्य शास्त्र विहितस्य कार्यस्य ज्ञानं वर्तते। अतः द्वयोः उच्छर्ग अपवाद शास्त्रयोः विषय व्यवस्थां कर्तुं स न पारयति। लक्ष्य भेद निश्चयोपि न भवति। अतः यथा कृतभोजनं कमपि कश्चित् वदति मा भोजनं कुरु, तत्र तस्य कथनं व्यर्थं भवति। भोजनं समाप्तमेव, तदनन्तरं यदि निषेधः करिष्यते तर्हि निषेधः व्यर्थः। एवं उच्छर्गसूत्रेण कार्ये निष्पन्ने निषेधसूत्रं व्यर्थं स्यात्। यदि सर्वत्र हलन्त्यम् इति उच्छर्गसूत्रं गत्वा इत्संज्ञां विदधाति, यथा यस् इत्यत्र उच्छर्गसूत्रं हलन्त्यम् इति सूत्रं तत्र गत्वा सकारस्य इत्संज्ञां विदधाति, तदनन्तरम् अपवादशास्त्रं न विभक्तौ तस्मा इति सूत्रं तत्र गत्वा यदि निषेधं करोति अत्र इत्संज्ञा मास्तु इति, तस्य निषेधस्य किमपि प्रयोजनं नास्ति। अतः अपवादशास्त्रस्य वैयर्थ्यभयात् आदौ अपवादशास्त्रस्य पर्यालोचनं क्रियते। ततः अपवादशास्त्रीय वाक्य विषयकं वाक्यम् उपकल्प्य मनसि निर्धार्य मनसि निधाय तद्वारा लक्ष्यं साध्नोति। अन्यथा सर्वत्र सर्वदा च शास्त्रबाधे विकल्पापत्तिः स्यात्। अर्थात् पूर्वं विधिशास्त्रस्य वाक्यार्थबोधः, पश्चात् निषेधशास्त्रस्य बोधः स्यात् इति अत्र न कश्चित् बाधकम्। परं लक्ष्येषु उच्छर्गसूत्रस्य प्रवृत्तिसमये अपवादविषयं परित्यज्य अवशिष्टेषु लक्ष्येषु उच्छर्गविधिः प्रवर्तते। अपवादविषयं विहाय उच्छर्गसूत्रस्य परवृत्तिस्थलं निश्चयं, यथा आदौ न विभक्तौ तस्मा इति सूत्रस्य अर्थज्ञानम् आवश्यकम्, एवं च अपवादविषयम् अर्थात् विभक्तिस्थः तवर्ग सकार मकारादीन् विहाय हलन्त्यं सूत्रस्य प्रवृत्तिः भवेत्। व्याकरणे भुक्तवन्तः इति न्यायस्य व्यभिचारशङ्का आगच्छति। व्याकरणशास्त्रे सु अं छवादीनां विभक्तीनाम् उत्पत्तेः अनन्तरं लोपलुगादीना तासां निवृत्तिः भवति। अर्थात् लता शब्दात् सुविभक्ति आगच्छति, तस्याः विभक्तेः लोपः भवति। एवं च समासः भवति, तदनन्तरं सुपधातु प्रातिपदिकयोः इत्यनेन सूत्रेण लुग् भवति। कुत्रचित्
सब्विकरणं भवति तस्य सब्विकरणस्य लोपः भवति तासां निवृत्ति। अतः भुक्तवन्तं प्रति मा भुङ्क्था इति न्यायः व्याकरणशास्त्रे उत्पन्नानां विभक्त्यादीनां लुका निवर्तन स्वीकारात् व्यभिचरितः। अर्थात अयं न्यायः न प्रवृत्तः इति शंका उदेति। अस्य समाधानं वस्तुतः अस्य न्यायस्य व्यभिचारवारणाय लुगादिस्थले विभक्त्यादेः अनुत्पत्तिरेव स्वीक्रियते। एवं च उक्तरीत्या न्यायः तद अन्य विषयः इति कल्पने व्यभिचार दोषः न स्यात्। यदि न्यायोऽयं न स्वीकरिष्यते तर्हि लुगादिना जातनिवृत्तौ स्वादिविधायकसूत्रस्य प्रामाण्याय विभक्तेः श्रवणं भवति। एवं च लुगादिशास्त्रस्य प्रामाण्याय तद्बोधिता निवृत्तिः करणीया इत्थम् उच्छर्ग अपवाद शास्त्रयोः द्वयोः प्रामाण्याय विकल्पः आपद्येत। कदाचित् लुक् कदाचित् श्रवणम् इति स्यात्। अतः पूर्वम् अपवाद शास्त्राणि अभिनिविशन्ते अर्थात् बुद्ध्यारूढ़ानि भवन्ति ततः उच्छर्ग शास्त्राणि लक्ष्य संस्कुर्वन्ति इति समाधानं नागेशेन प्रदत्तम्। लक्ष्यैकचक्षुष्कानाम् अर्थबोध प्रकारः कीदृशः भवेत् इत्यस्मिन् विषये विचारः करिष्यते। लक्ष्यैकचक्षुष्काः महर्षि पाणिनि प्रभृतयो वैयाकरणाः अपवाद शास्त्रीय वाक्यार्थबोधं विनापि अपवादस्थलं परित्यज्य उच्छर्गसूत्रेण लक्ष्य साधुत्वं कुर्वन्ति। यदि लक्ष्यैकचक्षुष्कः सूत्रं विहाय साधुत्वं जानाति तर्हि लक्षणस्य अर्थात सूत्रस्य आवश्यकता नास्ति इति शंका उदेति। अतः नागेशेन समाहितं तस्यापि शास्त्र प्रक्रिया स्मरण पूर्वक प्रयोगे एव धर्मोत्पत्तेः इति। अर्थात लक्ष्यैकचक्षुष्कस्यापि शास्त्र प्रक्रिया स्मरण पूर्वकं सूत्र सहित कार्यं विधाय साधु शब्द निर्देशे धर्म उत्पत्ति स्यात्। अन्यथा सूत्र स्मरण पूर्वक प्रयोगाभावे धर्मोत्पत्ति न भवति। अतएव उच्यते प्रकल्प्य च अपवाद विषयं ततः उच्छर्गः प्रवर्तते। अपवाद विषयं परित्यज्य तद अनन्तरं उच्छर्ग शास्त्रं प्रवर्तते इति अस्य न्यायस्य अर्थः। अत्र प्रकल्प्य शब्दस्य अर्थो भवति परित्यज्य इति। कयटमते प्रकल्प्य च इत्यस्य अर्थ प्रतिपादनम् उपस्थाप्यते। यतोहि अयं यः न्यायः वर्तते अस्य न्यायस्य अर्थ प्रतिपादने नागेश कयटयोः मतभेदः अस्ति। अत्र यत् प्रकल्प्य इति पदम् अस्ति तत्र प्रकल्प्य शब्दस्य अर्थः परित्यज्य इति नागेशेन प्रतिपादितं। प्रकल्प्य शब्दस्य अर्थः सम्पाद्य इति कयटेन प्रतिपादितं। प्रकल्प्य नाम अपवाद विषयं सम्पाद्य इति अर्थः प्रदर्शितः कयटेन। न सम्प्रसारणे इति वचनात् परस्य यणः पूर्वं सम्प्रसारणं पूर्वस्य तु तन्निमित्तः प्रतिषेधः इति अभ्यस्तसंज्ञा सूत्रे कयटः प्रतिपादयति। जीवन शब्दे उत्तरस्य यणः वकारस्य पूर्वं सम्प्रसारणे पूर्वस्य यकारस्य
तन्निमित्तः संप्रसारण निमित्तः प्रतिषेधः इति कयटेन उक्तम्। यदि युवन् शब्दात् सस् प्रत्यये वकारस्य पूर्वं संप्रसारणं विधाय पश्चात् यकारस्य संप्रसारणं प्राप्नुयात् तदा न संप्रसारणम् इत्यनेन अपवादेन संप्रसारणस्य निषेधः प्राप्नोति। परन्तु यूनः इति प्रयोगे युवन् सस् इति अवस्थायां श्व युवो मोघोनाम् इति सूत्रेण पूर्वयकारस्य संप्रसारणम् आदौ क्रियते पश्चात् वकारस्य संप्रसारणं तर्हि परत्र संप्रसारणस्य अभावात् न संप्रसारणे संप्रसारणम् इति निषेधस्य प्रवृत्तिर्न भवति। अतः अनया परिभाषया अपवाद विषय संपादन पूर्वकम् उच्छर्गसूत्रस्य प्रवृत्तिः करणीया इति कयटस्य अभिप्रायः। कयटमतस्य खण्डनम् अधुना उपस्थाप्यते। न संप्रसारणे संप्रसारणम् इति सूत्रस्थ भाष्य विरोधात् कयटमतं न युक्तम्। तत्र भाष्ये इदमेव निगदितं यत् यदि पूर्वस्य यणः संप्रसारणे पूर्वं स्यात् तदा न संप्रसारणे इति सूत्रस्य वैर्थ्यमेव स्यात्। यतोहि उदाहरणं न प्राप्यते। न संप्रसारणे इति सूत्रमेव ज्ञापयति परस्य न पूर्वस्य यणः संप्रसारणं प्रथमं भवति इति। अथवा संप्रसारणाश्रयस्य प्रतिषेधः इति अयुक्त। अर्थात संप्रसारणं निमित्तीकृत्य जायमानस्य संप्रसारणाच्च इति पूर्वरूपस्य प्रतिषेधः इष्यते। तेन यूनः इत्यत्र आदौ यकारस्य संप्रसारणे प्रथमयोः इति कृतदीर्घौकारेण सह प्राप्तस्य पूर्वरूपस्य अनेन प्रतिषेधात् यणादेशे यूनः इति रूपं निष्पन्नम्। यदि अनया परिभाषया यूनम् इत्यत्र पूर्वं वकारस्य संप्रसारणं पश्चात् यकारस्य इति सिद्धेत् तर्हि भाष्यकारेण सूत्रारंभ सामर्थ्यात् न्यासान्तरेण वा यत् समाधानं प्रदत्तं तदसंगतं स्यात्। अतः कयटेन यः परिभाषार्थः प्रदर्शितः स तु न युक्तः प्रकल्प्य परित्यज्य इत्यादि रूपेण परिभाषार्थः व्याख्येयः इति नागेश सिद्धान्तः। अपवाद वाक्यार्थं विना न उच्छर्ग वाक्यार्थः इत्यस्य खण्डनम् उपस्थाप्यते। अपवाद शास्त्रस्य वाक्यार्थबोधात् प्राक् उच्छर्गसूत्रस्य बोध न भवति इति केचन प्रतिपादयन्ति। नागेशेन मतमितं खण्डितं। वाक्यार्थबोधे पदार्थ उपस्थितिः कारणं भवति। पदपदार्थ उपस्थितौ आकांक्षादि सत्वे वाक्यार्थबोधे न किमपि बाधकम् अस्ति। न विभक्तौ तुष्माः इति सूत्रघटकाः उद्देश्यभूताः तुष्म पदार्थाः सन्ति। तेषां ज्ञानमात्रेण पादीनां न विभक्तौ इति सूत्रस्य प्रवृत्तिः जायते। ततः सुप्तिं रूपा या विभक्ति तस्याः अर्थज्ञानं सुलभं भवति। अधुना पाठ्यांश संग्रह उपस्थाप्यते। व्याख्या तु संपन्ना। हलन्त्यम् इति उच्छर्गसूत्रं सामान्य रूपेण अन्त्यस्थवर्णानाम् इत्संज्ञा विधीयते अनेन सूत्रेण। न विभक्तौ तुष्माः इति अपवादसूत्रं
विभक्तिस्थानां तवर्ग सकार मकाराणां इत्संज्ञा निषिध्यते अनेन सूत्रेण। हलन्त्यं न विभक्तौ तुस्माः इति अनयोः अनन्याश्रयो भवति। अपवाद सूत्रस्य वाक्यार्थबोधात् प्राक् उच्चर्ग सूत्रस्य पदपदार्थ उपस्थितौ वाक्यार्थबोध जायते। अभाव ज्ञाने प्रतियोगी ज्ञानम अपेक्षते। प्रतियोगी ज्ञाने अभाव ज्ञानम नावश्यकम। लक्षणम पाणिनीय सूत्रम एकम प्रधानम चक्षुः ज्ञापकम यस्य स लक्ष्यैक चक्षुष्कः। लक्ष्यम एकम प्रधानम चक्षुः ज्ञापकम यस्य स लक्ष्यैक चक्षुष्कः पाणिनीयादिः। लक्ष्यैक चक्षुष्कः च अपवाद विषयं परित्यज्य प्रकल्प्य शब्दस्य परित्यज्य अर्थ प्रदर्शितः नागेशेन। कयटमते प्रकल्प्य शब्दस्य अर्थो भवति सम्पाद्य। पूर्वं हि अपवादाः अभिनिविशन्ते इत्यत्र अभिनिविशन्ते इत्यस्य बुद्ध्यारूढा भवन्ति इत्यर्थः। अधुना यत् द्वितीयं सूत्रम् अस्ति आदिरन्तेन सहेता इति, तस्य सूत्रस्य विषये विचारः करिष्यते। आदौ उपक्रमः। आदिरन्तेन सहेता इति संज्ञासूत्रम्। अनेन सूत्रेण अणादि संज्ञा विधीयते। आदिरन्तेन सहेता सूत्रेण याः संज्ञाः विधीयन्ते ताः संक्षिप्यन्ते वर्णाः यत्र इति व्युत्पत्त्या बाहुलकात् अधिकरणे घञ् प्रत्यये प्रत्याहार पदं सिद्धम्। आदिरन्तेन सहेता इति सूत्रं प्रणीय प्रत्याहार निर्माण पद्धतिः प्रदर्शिता पाणिनिना। आदिरन्तेन इति कृतासु अणादिषु संज्ञासु योगरूढ़ः परिभाषा शब्दः। लाघवेन शास्त्र प्रवृत्त्यर्थं प्रत्याहारः निर्मितः। प्रत्याहार माध्यमेन लाघवेन शास्त्र प्रवृत्तिर्भवति। संज्ञाद्वारेण एव चतुर्दश सूत्राणाम् उपयोग भवति। अनेन सूत्रेण त्रयश्चत्वारिंशत् संज्ञाः निर्मीयन्ते। अर्थात् पाणिनीय व्याकरणे त्रयश्चत्वारिंशत् संख्यकाः प्रत्याहाराः व्यवहृताः। अच् प्रत्याहारे सर्वे स्वरवर्णाः सन्ति। चतुर्षु सूत्रेषु सर्वे स्वरवर्णाः पठिताः। अच् प्रत्याहारे सर्वे स्वरवर्णाः सन्ति। हल् प्रत्याहारे सर्वे व्यञ्जनवर्णाः। समुपदिष्टाः दशसु सूत्रेषु येषाम् उल्लेखः कृतः। वर्णानां पंचमवर्णाः न्यमवर्णम् इति सूत्रे हम प्रत्याहारे विराजन्ते। वर्गाणां चतुर्थवर्णाः झवञ् घटदस् इति सूत्रद्वये झस् प्रत्याहारे पठ्यन्ते। वर्गाणां तृतीयवर्णाः जवगडदस् इति सूत्रे झस् प्रत्याहारे वर्तन्ते। वर्गाणां द्वितीयवर्णाः प्रथमवर्णाश्च ख फ छ ठ थ च ट तव् अपय इति सूत्रद्वये खय प्रत्याहारे उपदिष्टाः सन्ति। चतुर्दश माहेश्वर सूत्रेषु चतुर्दश अनुबन्धाः सन्ति। तैः निर्मिताः संज्ञाः प्रत्याहाराः त्रयश्चत्वारिंशत् वर्तन्ते। अधुना उपस्थाप्यन्ते। र प्रत्याहारम् अपि केचन स्वीकुर्वन्ति एतद् विहाय। अधुना सूत्रार्थः विविच्यते। अत्र सूत्रे चत्वारि पदानि सन्ति। आदिः प्रथमान्तम्, अन्त्येन तृतीयान्तम्, सः अव्ययपदम्, इता तृतीयान्तं पदम्, स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रात् स्वम् इति पदम् अनुवर्त्य षष्ठ्या विपरिणम्यते। स्वस्य इति अन्ते भवः अन्त्यः। अन्त्येन इता सहित आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इति सूत्रार्थः। यथा
वृद्धिरादैच अदेङ्गुण इत्यादौ संज्ञा उच्चारिता संगी च निर्दिष्टः तथैव आदिरन्त्येन सूत्रे संज्ञा संगिनोः उच्चारणं न कृतम् आद्यन्त घटित संज्ञा स्वं संगिनं बोधयति। अधुना आद्यन्त शब्दार्थ विचारः उपस्थाप्यते। आद्यन्त शब्दौ अवयवार्थे रूढौ। आदि शब्दस्य अर्थः आदिभूत अवयवः। अन्त्यस्य अर्थो भवति अन्त्यभूतावयवः अर्थात आदि अवयवः अन्त्य अवयवश्च द्वाभ्याम अवयवाभ्याम समुदायस्य आक्षेपः स्वस्य संगे। पूर्वस्मिन् सति यस्मात् परं नास्ति स अन्त्यः, परस्मिन् सति यस्मात् पूर्वं नास्ति स आदि। आद्यन्त शब्दयोः उच्चारणेन मध्यमवर्णाः आक्षिप्यन्ते। सूत्रे आदिग्रहणस्य किं प्रयोजनम् इत्यस्मिन् विषये विचारः करिष्यते। अत्र सूत्रे आदिपद उपादानाभावेपि आक्षेपात् एव आदिशब्दस्य लाभो भवति। यतोहि आदिं विना अन्त्यत्वं नोपपद्यते। अतः सूत्रे आदिग्रहणं व्यर्थम् इति शंका आयाति। अन्त्यशब्देन पूर्वेषाम् आक्षेपात् इगादि प्रत्याहारे अकारादिग्रहणं मा भूत् इति नागेशेन समाहितम्। अर्थात अन्त्यत्वस्य पूर्वं निरूपितत्वेन एक प्रत्याहारे पूर्वत्वस्य इकारे इव अकारेपि सत्वात् एक प्रत्याहारे अकारस्य ग्रहणापत्तेः वारणाय सूत्रे आदिपदम् उपात्तम्। सूत्रे आदिपद उपात्ते तु इक् प्रत्याहारे ईकारः एव आदिः न तु अकारः इति ज्ञायते। सूत्रे यदि आदिग्रहणं न क्रियते तर्हि अन्त्येन पूर्वेषां वर्णानाम् आक्षेपो भवति। तेन इगादि प्रत्याहारे ककारात् अन्त्याक्षरात् पूर्वो यथा उकारः इकारः वर्तते तथैव अकारोऽपि। अतः एक प्रत्याहारे अकारस्य वारणाय सूत्रे आदिपदम् उपात्तम्। सूत्रे अन्त्यग्रहणस्य प्रयोजनम् आलोच्यते। सूत्रे अन्त्यपदस्य ग्रहणाभावे आदिपदेन अन्त्यस्य आक्षेपात् यस्य कस्यापि अन्त्यत्वेन ग्रहणं स्यात् तेन ईण् प्रत्याहारे ण्यकारादीनां ग्रहणं भविष्यति। यथा ईण् प्रत्याहारे ईकारम् आरभ्य लण्सूत्र घटक यकार पर्यन्तं बोधो भवति तथैव न्यमगुणनम् इति सूत्र घटक न्यकार पर्यन्तम् अपि भवितुम् अर्हति। अतः इणादि प्रत्याहारे न्यादीनां ग्रहणं वारणाय सूत्रे अन्त्यपदं प्रदत्तम् पाणिनिना। उभयोः पदयोः उपादाने तु तद अपेक्षया अवशिष्टं किंचित अस्ति इति अनुमीयते। एवं च उभयोः आद्यन्तयोः ग्रहणेन मध्यगानाम् इति लभ्यते। सूत्रे संज्ञा संगे निरूपणं क्रियते। अधुना अत्र आद्यन्ताभ्याम् अवयवत्वेन बोधकाभ्याम् आद्यन्त घटितः समुदायः आक्षिप्यते। यथा अयोन् रुलुक् इत्यादि घटितः समुदायः एष एव संज्ञे अनादि संज्ञा बुद्ध्यः तस्य समुदाय रूपस्य एकस्मिन् उदाहरणे
लक्ष्ये प्रयोगो न दृश्यते। अतः सामर्थ्यात् प्रत्येकस्मिन् वर्णे संज्ञित्वं व्यवहृतम् एवं च अनादिः संज्ञा भवति। बोध्यत्व समये अन्त्यवर्णस्य संज्ञित्व प्रयुक्तं कार्यं न भवति, यतो हि अन्त्यवर्णस्य हलन्त्यमिति सूत्रेण इस संज्ञायां तस्य लोपः इति लोपो विधीयते। अतः अन्त्याक्षरस्य निवृत्तिर्भवति। स्वस्य च रूपस्य इत्यर्थ प्रतिपादन उपायः प्रस्तूयते। अन्त्येन इता सहित आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इति सूत्रार्थ प्रदर्शितः सिद्धांत कौमुद्यां भाष्ये च। समुदाये अजादि संज्ञायाः फलाभावात् प्रत्येकस्मिन् वर्णे सा संज्ञा भवति, यथा अणिति। अत्र अ इ उ इति प्रत्येकस्मिन् वर्णे अण् संज्ञा प्रयुज्यते। तथा च अनया रीत्या प्रत्याहारे आदेः ग्रहणस्य उपादानात् तस्य संग्रहाय स्वस्य च रूपस्य इति उक्तिः भाष्ये सिद्धांत कौमुद्यां च पूर्वोक्त युक्ति मूलिका एव। तदुक्तं नागेशेन एतत् फलित कथनमेव भाष्ये मूले च स्वस्य रूपस्य इति उक्तम्। स्वमिति अनुवर्तनस्य प्रत्याख्यानं नागेशैः कृतं, तत् अधुना आलोच्यते। स्वं रूपं शब्दस्य अशब्द संज्ञा इति सूत्रात् स्वम् इति पदम् अनुवर्तते। अनुवर्तमानं प्रथमान्त पदं षष्ट्यन्ततया विपरिणम्यते। तथा च स्वस्य च रूपस्य इति व्याख्यातं प्रौढ़मनोरमायां दीक्षितेन। वस्तुतः नागेशेन व्याख्यानमिदं प्रत्याख्यातं। स्वं रूपम् इति सूत्रात् स्वपदम् अनुवर्त्य स्वस्य च इति व्याख्यानं निष्प्रयोजनम्। अनुवृत्तिं विनापि उक्तरीत्या कार्यनिर्वाह स्यात्। एवं च अनुवृत्तौ किमपि फलं नास्ति इति नागेशस्य आशयः। सूत्रे इतापद उपादानस्य फलं प्रस्तूयते। चतुर्दश सूत्रैः साकम् आदिरन्त्येन सहेता इति सूत्रस्य एकवाक्यतया तत्सूत्राणाम् अन्त्यस्य एव वर्णस्य ग्रहणं भवति। अतः इता इति पदस्य ग्रहणं किमर्थम् इति प्रश्नः आयाति। न्यमवर्णनम् इति णकारादिभिः प्रत्याहारो मा भूत् इति नागेशः समाधत्ते। अर्थात् सूत्रे ईद्ग्रहणाभावे चतुर्दश सूत्रैः सह एकवाक्यत्वेपि अन्त्यपदेन सूत्रस्य अन्त्यस्यैव ग्रहणम् इत्यत्र किमपि प्रमाणं नास्ति। तथा च अन्त्यपदेन विवक्षित समुदाय अन्त्यत्वस्य न्यमवर्णनम् इति सूत्रस्थ णकारस्यापि ग्रहणं स्यात्। तं णकारम् अन्त्यत्वेन स्वीकृत्य इणादि प्रत्याहार सिद्धौ दोषः आपद्यते। अतः तत्परिहाराय सूत्रे इता इति पदम् उपात्तम्। इता पदग्रहणे तु न्यमगणनम् इति सूत्रस्य णकारो न इत्संज्ञकः। अतः न तेन प्रत्याहारः निर्मीयते। सूत्रे सहग्रहणस्य प्रयोजनम् उपस्थाप्यते। सूत्रे सहपद उपादानात् अन्त्यवर्णसहितस्य आदिवर्णस्य संज्ञावाचकत्वं सिद्धान्तितं। सहग्रहणात् समुदाये एव संज्ञा। आदिमात्रस्य संज्ञारूपत्वं
अन्त्यस्य द्योतकत्वम् अतएव विशिष्टात् विभक्ति उत्पत्तिरिति केचित् वदन्ति, परन्तु नागेशमते समुदाय एव संज्ञा। अतः विशिष्टात् इकः इति समुदायात् विभक्ति उत्पद्यते, किंतु केवलम आदिमात्रात् इ इत्यस्मात् विभक्ति उत्पत्ति न भवति। आद्यन्तयोः संगतिः प्रदर्श्यते। अधुना अन्त्यस्य वर्णस्य इत्संज्ञा लोपाभ्यां निवृत्तिर्भवति। अतः अन्त्यवर्णस्य अभावात् अन्त्येन सह आदिरिति कथनम् असंगतम् इति शंका उदेति। वस्तुतः अयोन इत्यादिषु वर्णसमाम्नाय सूत्रेषु अन्त्यस्य वर्णस्य इत्संज्ञकत्वेपि इको यणचि इत्यादि सूत्र घटकेषु इणादि शब्देषु इत्संज्ञा प्रवृत्तिः न भवति। इत्संज्ञायाः अभावात् प्रत्याहारः कथं सिद्ध्यति इति जिज्ञासायां नागेशेन उक्तं यत् अन्त्येन इत्यस्य इदन्त्य सदृशेन इति अर्थात् इता इत्यनेन इत सदृशेन इत्यर्थ स्वीकारात् तस्य इत्व अभावेपि इत सादृश्यम् अस्त्येव। व्यक्तिपक्षेपि प्रत्युच्चारणं शब्दानां भेदात् सादृश्य निबन्धनम् एव तद्रूपतां स्वीकृत्य शास्त्राणि प्रवर्तन्ते। इन् प्रत्याहारः परेण नकारेण इति विचारः उपस्थाप्यते। अयुण् सूत्रे णकार अनुबन्धो वर्तते, लण् सूत्रेपि णकार अनुबन्धो अस्ति। अतः इन् प्रत्याहारः पूर्वेण नकारेण अथवा परेण अथवा विकल्पेन इति संदेहो भवति। वस्तुतः इन् प्रत्याहारः सर्वत्र परेण नकारेण गृह्यते। अत्र अचिष्णु धातु इति सूत्रे यवोः इति निर्देशः अत्रार्थे प्रमाणम्। यदि पूर्वेण नकारेण इन् प्रत्याहारः स्यात् तदा अचिष्णु इति सूत्रे लाघवात् यवोः इत्यस्य स्थाने इणः इति व्यवहरेत्, परन्तु पाणिनिना एतादृश व्यवहारो न कृतः। अनेन ज्ञायते इन् प्रत्याहारः पूर्वेण नकारेण न भवति। परेण नकारेण इन् प्रत्याहारे तु ईकार ऊकार अतिरिक्तानां बहूनां वर्णानां ग्रहणं स्यात्। अतः इण् निर्देशं विहाय अचिष्णु इति सूत्रे यवोः इति निर्देशः कृतः। अधुना विचारः संपन्नः। आदिरन्त्येन सहेता इति सूत्रस्य व्याख्यानं समाप्तं। पाठ्यांश संग्रह एव उपस्थाप्यते। आदिरन्त्येन सहेता इति संज्ञासूत्रम्। अनेन सूत्रेण अनादि संज्ञाः विधीयन्ते। आद्यन्त घटित संज्ञा स्वं संज्ञिनं बोधयति। पूर्वस्मिन् सति यस्मात् परं नास्ति सः अन्त्यः, परस्मिन् सति यस्मात् पूर्वं नास्ति स आदिः। आद्यन्त शब्दयोः उच्चारणेन मध्यम वर्णाः आक्षिप्यन्ते। समुदाय एव संज्ञे समुदाय रूपस्य एकस्मिन् लक्ष्ये प्रयोगाभावात् प्रत्येकस्मिन् वर्णे संज्ञित्वम्। अन्त्यवर्णस्य संज्ञित्व प्रयुक्तं कार्यं न भवति। इत्संज्ञालोपाभ्यां निवृत्तिः भवति। स्वं रूपम् इति सूत्रात् स्वं पदम् अनुवर्त्य स्वस्य इति व्याख्यानं न करणीयम्। इन् प्रत्याहारः सर्वत्र परेण नकारेण इति सम्।